सर्वेभ्यो नमो नमः। मम नाम प्रगतिप्रियदर्शिनी प्रधान। अहं केन्द्रीयसंस्कृतविश्वविद्यालयस्य श्रीमहाराजा रणवीरसिंह परिसरस्य शिक्षाशास्त्रविद्याशाखायाः द्वितीयवर्षस्य छात्राध्यापिका अस्मि। मम अनुक्रमाङ्कः 91। अद्य मम विषयमस्ति सूचनाधिकारः, रैट् टु इन्फर्मेशन्। सूचनाधिकारः नाम नागरिकानाम् एकः महत्त्वपूर्णः अधिकारः अस्ति, येन ते शासनं विविधः सूचनां प्राप्तुं शक्नुवन्ति। भारतदेशे एषः अधिकारः सूचना का अधिकार अधिनियम 2005 इति विधिना विधीयते स्थापितः अस्ति। अस्य अधिनियमस्य मुख्यः उद्देश्यः शासनकार्येषु पारदर्शिता उत्तरदायित्वं च वर्धयितुम् अस्ति। सूचनाधिकारस्य अर्थः: सूचनाधिकारः सः अधिकारः अस्ति येन प्रत्येकः नागरिकः कस्यचित् अपि सरकारिविभागस्य कार्यसम्बद्धाः सूचना ज्ञातुम् अधिकारवान् भवति, अर्थात् जनाः शासनस्य कार्याणि ज्ञातुम् अर्हन्ति। आवेदनप्रक्रिया: सूचनाप्राप्ते नागरिकः लिखितरूपेण आवेदनं दातुं शक्नोति। साधारणपत्रेण सम्बन्धितः विभागाय प्रेषणम् अथवा आन्लैन् माध्यमेन आवेदनं। सामान्यतः शुल्कं 20 देयं भवति। समयसीमा: सरकारिविभागाः प्रायः 30 दिवसानाम् अन्तरे उत्तरं दातुं बाध्यः भवति। यदि समयान्तरं न लभ्यते तर्हि नागरिकाः उच्चतरः अधिकारिणां प्रति अपीलं कर्तुं शक्नोति। महत्त्वं: सूचनाधिकारस्य महत्त्वं बहु अस्ति। शासनकार्येषु पारदर्शिता वर्धते, भ्रष्टाचारः न्यूनीक्रियते, जनाः स्व अधिकारान् प्रति जागरूकाः भवन्ति, शासनम् उत्तरदायी भवति। उपसंहारः: अतः सूचनाधिकारः लोकतन्त्रस्य एकः आधारभूतः स्तम्भः अस्ति। अयम् अधिकारः जनानां सशक्तीकरणं करोति तथा च शासनस्य कार्याणि अधिकं स्पष्टानि उत्तरदायिनी च करोति। अस्तु, धन्यवादः। नमो नमः।